स्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करल्लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। सिद्धान्तबिन्दोः सिद्धान्तबिन्दौ दशश्लोक्याः अष्टमस्य श्लोकस्य व्याख्यानं प्रचलति। सर्वञ्च सृष्टिप्रलयादिकं स्वप्नसृष्टिप्रलयवत् अपारमार्थिकम् अपि वासनादार्ढ्यात् व्यवहारक्षमम् इति न मायिकत्वे अपि तुच्छत्वप्रसङ्गः। कस्यचित् एवं शङ्का स्यात्, सिद्धान्तिनः मते सर्वं जगत् अवास्तवं भवति, अपारमार्थिकं भवति। एवं चेत् जगतः निरूपणं व्यर्थम् इति कस्यचित् शङ्का स्यात्। तत्र इदमुत्तरम्, यद्यपि सर्वं सृष्टिप्रलयादिकं सृष्टिः स्थितिः प्रलयः एतत् सर्वम् अपारमार्थिकं स्वप्नप्रपञ्चवत् स्वप्नसृष्टिप्रलयवत् इदं जाग्रत्सृष्टिप्रलयादिकम् अपि अपारमार्थिकं भवति। तथापि अस्य निरूपणस्य वैयर्थ्यं नास्ति। कुतः? यद्यप्येतत् न पारमार्थिकं तथापि व्यवहारक्षमं वर्तते, न तु गगनारविन्दवत् अत्यन्तम् असत् किन्तु व्यवहारयोग्यम् अस्ति इति कृत्वा अस्य निरूपणं व्यर्थं न भवति इति तस्य उत्तरम्। वासनादार्ढ्यात्, वासनादार्ढ्यात् इत्युक्ते सत्यत्वबुद्धिदार्ढ्यात्, अज्ञानिनाम् अस्मिन् जगति सत्यत्वबुद्धिर्वर्तते। यावत्पर्यन्तम् अस्मिन् जगति सत्यत्वबुद्धिर्वर्तते तावत्पर्यन्तम् अस्मिन् जगति व्यवहारः अपि भवति, व्यवहारक्षमत्वम् अपि स्यात् इति मायिकत्वे अपि अस्य जगतः तुच्छत्वप्रसङ्गः निवारितो भवति। तस्मात् अस्य जगतः सृष्ट्यादेर्निरूपणं व्यर्थं न भवति इत्यभिप्रायः। यथा च एतत् तथा व्यक्तम् आकरे, एतत् नाम जगत् अत्यन्तं तुच्छं न भवति इत्येतत् आकरग्रन्थेषु स्पष्टम् उदीरितमस्ति। भाष्यादिषु ग्रन्थेषु स्पष्टमुक्तं वर्तते।
एवं स्थिते जागरणादिव्यवस्था उच्यते। एवं स्थिते नाम जगतः अपारमार्थिकत्वे अपि तुच्छत्वं नास्ति, तस्मादेतस्य निरूपणं सार्थकं भवति इत्येवं स्थिते सति जागरणादिव्यवस्था उच्यते। नाम अस्यां सृष्टौ जाग्रदवस्था का, स्वप्नावस्था का इत्येतत् सर्वं विचार्यते। कीदृशी अवस्था जाग्रदवस्था इत्यभिधीयते इत्येतत् आदौ निरूप्यते। इन्द्रियवृत्तिकालीनार्थोपलम्भो जागरणम् इति जाग्रदवस्थायाः जागरितस्य लक्षणम् एवमुक्तं भवति। प्रायः अन्यत्र क्वचित् इन्द्रियैरर्थोपलब्धिर्जागरितम् इत्यस्ति। इन्द्रियैः अर्थोपलब्धिर्जागरितम् इति जागरितस्य लक्षणम् अन्यत्र दृश्यते, किन्तु तस्मिन् लक्षणे ईषत् अव्याप्तिदोषो वर्तते। यदि इन्द्रियैः अर्थोपलब्धिर्जागरितम् इति लक्षणं वदामश्चेत् तत्र क्वचित् अव्याप्तिर्भवति। कुत्र अव्याप्तिः इति चेत् जाग्रदवस्थायाम् अस्माभिः कदाचित् रज्जुसर्पादीनाम् अनुभवो भवति। जाग्रदवस्थायां यः भ्रमः अनुभूयते, रज्जुसर्पादीनां यः अनुभवो भवति भ्रमात्मकः, तत्र अस्य लक्षणस्य अव्याप्तिर्भवति। तत् कथमित्युक्ते रज्जुसर्पः इन्द्रियैर्न ज्ञायते। सिद्धान्ते भ्रमः इन्द्रियजन्यः न भवति इत्यभ्युपगमः। नाम भ्रमात्मकं ज्ञानं साक्षिप्रत्यक्षम् इति अस्माभिः स्वीक्रियते। यद्यपि तत्र इन्द्रियसंप्रयोगः अपेक्षितः अस्ति, रज्जुसर्पस्य प्रत्यक्षे यद्यपि इन्द्रियसंप्रयोगः अपेक्षितो भवति, तथापि तत्र अनुभूयमानः सर्पः न इन्द्रियप्रत्यक्षः, सः साक्षिप्रत्यक्षः इत्येव सिद्धान्तः। तस्मात् यदि इन्द्रियैरर्थोपलब्धिर्जागरितम् इति वदामश्चेत् जागरिते उत्पद्यमाने भ्रमात्मके ज्ञाने अव्याप्तिर्भवति इति कृत्वा ईदृशं लक्षणमुक्तं वर्तते। इन्द्रियवृत्तिकालीनार्थोपलम्भः जागरणम् इति एवमुक्ते सति तत्रापि तत्र अव्याप्तिर्न भवति, रज्जुसर्पादिषु रज्जुसर्पादिज्ञानेषु अव्याप्तिर्न भवति। कथमिति चेत् यद्यपि रज्जुसर्पः साक्षिभास्यः, तथापि सः अनुभवः इन्द्रियवृत्तिकालीनो भवति,
नाम यस्मिन् काले इन्द्रियाणां वृत्तिः वर्तते तस्मिन्नेव काले रज्जुसर्पस्य अनुभवो भवति। तस्मात् तत्रापि जागरणस्य लक्षणं संगच्छते इति कृत्वा सः अव्याप्तिदोषः परिहृतो भवति। तस्मादेवं लक्षणम् अभिहितम् इन्द्रियवृत्ति कालीन अर्थोपलम्भः जागरणम् इति। एतत् मूले एव अग्रे स्पष्टीक्रियते। तत्र च मूर्तं विराडाख्यं भोग्यं प्रत्यक्षादिप्रमाणषट्केन व्यवह्रियमाणत्वात् व्यावहारिकं विश्वाख्येन जीवेन उपभुज्यते। तत्र नाम जाग्रदवस्थायां जागरणे मूर्तं विराडाख्यं भोग्यम् जागरणे यद् भोग्यं वर्तते तत् मूर्तं भवति। तस्य भोग्यस्य नाम विराडिति। विराडाख्यं भोग्यम् इदं भोग्यं प्रत्यक्षादि प्रमाणषट्केन व्यवह्रियमाणत्वात् व्यावहारिकम् जागरणे यद् भोग्यं वर्तते तत् व्यावहारिकम् इत्युच्यते। कुतः व्यावहारिकम् इति चेत् प्रत्यक्षादि प्रमाणषट्केन व्यवह्रियमाणत्वात् व्यावहारिकम्। विश्वाख्येन जीवेन उपभुज्यते इदं व्यावहारिकं भोग्यजातं विश्वाख्येन जीवेन नाम जाग्रदवस्थायां यः जीवो वर्तते सः विश्व इत्युच्यते। जाग्रदवस्थाभिमानी जीवः विश्वः इत्युच्यते इति शास्त्रे प्रसिद्धम्। विश्वाख्येन जीवेन उपभुज्यते स च देहेन्द्रियादिषु प्रवेशात् व्यापनाद्वा विश्व इत्युच्यते विषप्रवेशने विषलव्याप्तौ इति च स्मरणात्। इदानीं विश्वः इति नामः कथं क्रियते? जाग्रदवस्थाभिमानिनः जीवस्य विश्वः इति नाम कथमागतम् इत्येतदुच्यते। विश्वशब्दस्य उभयथा निर्वचनं संभवति। तत्कथमित्युक्ते विषप्रवेशने विशति प्रविशति इति विश्वः इति एकं निर्वचनम्। विषप्रवेशने धातोः विश्वः विशति शरीरे प्रविशति इति विश्वः। अपरं निर्वचनं विषलव्याप्तौ इति व्याप्नोति इत्यस्मिन् अर्थे विश्वः इति शब्दः। तदेवोच्यते स च सः नाम जाग्रदवस्थाभिमानी जीवः देहेन्द्रियादिषु प्रवेशात् सः देहेन्द्रियादिषु प्रविष्टो वर्तते। नाम अयं जीवः जाग्रदवस्थाभिमानी जीवः
देहे सर्वत्र प्रविष्टो वर्तते, आनखाग्रात् प्रविष्टो वर्तते, नखाग्रम यावत् अस्मिन् शरीरे प्रविष्टः अस्ति विश्वः, तैजसः तथा प्रविष्टो नास्ति, देहे तथा प्रविष्टः नास्ति। तस्मादेव स्वप्नावस्थायाम् अस्माभिः शरीरं नानुभूयते। शरीरे शरीरं कश्चन स्पृशति चेद् अस्माकं अनुभवो न भवति, कुतः तैजसः शरीरे सर्वत्र प्रविष्टो न तिष्ठति। किन्तु विश्वः शरीरं सर्वत्र प्रविश्य तिष्ठति, देहेन्द्रियादिषु प्रवेशात् विश्वः इत्युच्यते इति विश्वशब्दस्य एकं व्याख्यानम्। अपरं देहेन्द्रियादिषु व्यापनाद्वा विश्वः, देहेन्द्रियादिकं व्याप्नोति इति वा विश्वः इत्युच्यते। विषप्रवेशने विषलव्याप्तौ इति च स्मरणात्, एवम् उभाभ्यां धातुभ्यां विश्वशब्दस्य निष्पत्ति संभवति। अत्र यद्यपि विश्वेन अमूर्तम् अव्याकृतं च अनुमानादिना अनुभूयते, तथापि व्यावहारिकं सर्वं विश्वेन एव ज्ञायते इति नियमात् स्थूलशरीरोपाध्यभिमानित्वाच्च न तस्य अवस्थान्तरव्यापकत्वम्। इदानीं कस्यचित् शङ्का भवेत्, अयं विश्वः न केवलं मूर्तम् अनुभवति किन्तु अमूर्तम् अव्याकृतम् अपि जानाति। कथं जानाति इति चेत् अनुमानादिना जानाति। प्रमुखतः स्मरणद्वारकेण अनुमानेन ज्ञातुं शक्नोति। यथा मया विश्वः एवम् अनुमानं कुर्यात्, मया स्वप्नप्रपञ्चः स्मृतः स्मर्यते, मया इदानीं स्वप्नप्रपञ्चः स्मर्यते, तत् स्मरणम् अनुभवपूर्वकं भवितुमर्हति। तस्मात् स्वप्नप्रपञ्चः आसीत् इत्येवं सः अनुमानेन अमूर्तं ज्ञातुं शक्नोति। तथैव अव्याकृतम् अपि अनुमानादिभिः प्रमाणैः ज्ञातुं शक्नोति। मम अज्ञानम् अस्ति इति अनुमातुं शक्नोति। तस्मात् विश्वः न केवलं मूर्तं प्रपञ्चं पश्यति किन्तु अमूर्तम् अव्याकृतं च अनुभवति। एवं चेत् अयं विश्वः अवस्थान्तरव्यापी भवेत्। यदि अयमेव विश्वः अमूर्तम् अव्याकृतं च अनुभवति चेत् अयम् अवस्थान्तरव्यापी भवेत्। विश्वः एव स्वप्नादिकम् अपि अनुभवति इति कस्यचिदाशङ्का स्यात्। तस्य उत्तरमित्थं वर्तते, यद्यपि
सः अमूर्तादिकं जानीयात् तथापि विश्वः इति कः उच्यते इति चेत् यः यः एव जाग्रदवस्थाम् अनुभवति अथवा यः एव स्थूलशरीरोपाध्यपि अभिमानी भवति सः विश्वः इत्युच्यते। एवमुक्ते सति विश्वस्य अवस्थान्तरव्यापित्वं न भवति, सः जाग्रदवस्थायाम् एव अस्ति। स्थूलशरीराभिमानी विश्वः जाग्रदवस्थायाम् एव अस्ति इति तस्य अवस्थान्तरव्यापकत्वं व्यावृत्तं भवति। अत्र यद्यपि विश्वेन अमूर्तम् अव्याकृतं च अनुमानादिना अनुभूयते, अत्र इत्युक्ते अस्याम् अवस्थायां जाग्रदवस्थायाम् एव विश्वेन अमूर्तम् अव्याकृतं च अनुमानादिना अनुभूयते, अनुभूयते इत्युक्ते ज्ञायते इत्यभिप्रायः। तथापि व्यावहारिकं सर्वं विश्वेन एव ज्ञायते, व्यावहारिकं सर्वं विश्वेन एव ज्ञायते, एतत् तैजसादिना न ज्ञायते, केवलेन विश्वेन एव ज्ञायते इति नियमात्। अपि च स्थूलशरीरोपाध्यभिमानित्वाच्च विश्वः एव स्थूलशरीरोपाध्यभिमानी भवति न तु तैजसप्राज्ञौ इति। तस्मात् तस्य अवस्थान्तरव्यापकत्वं नास्ति। अवस्थान्तरव्यापकत्वं नास्ति इत्युक्ते विश्वः एव तैजसादिकं भवितुं नार्हति। नाम तैजसादिभ्यः अस्य वैलक्षण्यं भवति इत्यभिप्रायः। कथं विश्वः तैजसात् प्राज्ञाद्वा विलक्षणः कथं भवति इत्युक्ते इदं तस्य उत्तरम्। नाम चोद्यमित्थं भवितुमर्हति यत् तैजसेन अनुभूयते, यत् अमूर्तं तैजसेन अनुभूयते, तत् विश्वेनाप्यनुभूयते। अथवा यत् अव्याकृतं प्राज्ञेन अनुभूयते तदपि विश्वेन अनुभूयते इति कृत्वा विश्वस्य ताभ्यां विलक्षणत्वं कथं भवितुमर्हति इति कश्चन पृच्छेत्। तदा तस्य इदमुत्तरं, यद्यपि विश्वेन अव्याकृतादिकम् अनुभूयते तथापि यत् ताभ्यां न अनुभूयते, नाम यः स्थूलप्रपञ्चः मूर्तप्रपञ्चः प्राज्ञेन वा तैजसेन वा न अनुभूयते तत् विश्वेन अनुभूयते इति विश्वस्य वैलक्षण्यम्। अपि च प्राज्ञस्य तैजसस्य च स्थूलशरीरेण अभिमानः नास्ति। स्थूलशरीराभिमानः प्राज्ञस्य वा तैजसस्य वा नास्ति। वस्तुतः विश्वस्य त्रिषु अपि शरीरेषु अभिमानः वर्तते। विश्वस्य कारणशरीरेण अपि शरीरे अपि अस्माकम् अभिमानः अस्ति, सूक्ष्मशरीरे अप्यस्ति, स्थूलशरीरे अप्यस्ति विश्वस्य। किन्तु तैजसस्य स्थूलशरीरे अभिमानः नास्ति इति विश्वस्य तस्माद् वैलक्षण्यम् इत्यभिप्रायः।
ಶುಕ್ತಿರಜತಾದಿ ಜ್ಞಾನಾನ ಅಪ್ರಾಮಾಣಿಕತ್ವಾತ್ ತದ್ವಿಷಯಸ್ಯ ಅವ್ಯಾವಹಾರಿಕತ್ವೇ ಅಪಿ ಇಂದ್ರಿಯಂ ವ್ಯಾಪಾರ ಕಾಲೀನತ್ವಾತ್ ಜಾಗರಣತ್ವೋಪಪತ್ತಿಃ. ಮಯಾ ಪೂರ್ವಂ ಯದುಕ್ತಂ ಜಾಗ್ರದವಸ್ಥಾಯಾಃ ಲಕ್ಷಣಂ ಇಂದ್ರಿಯವೃತ್ತಿ ಕಾಲೀನಾರ್ಥೋಪಲಂಭಃ ಜಾಗರಣಂ ಇತಿ. ಜಾಗ್ರದವಸ್ಥಾಯಾಃ ಲಕ್ಷಣಂ ಕಿಮರ್ಥಂ ಕ್ರಿಯತೆ ಇತಿ ತದತ್ರ ಸ್ಪಷ್ಟೀಕ್ರಿಯತೆ. ಯದಿ ಇಂದ್ರಿಯೈರರ್ಥೋಪಲಬ್ಧಿರ್ಜಾಗರಂ ಇತಿ ಉಚ್ಯತೆ ಚೇತ್, ಶುಕ್ತಿರಜತಾದಿಷು ಶುಕ್ತಿರಜತಾದಿ ಜ್ಞಾನೇ ಅವ್ಯಾಪ್ತಿಃ ಸ್ಯಾತ್, ಕುತಃ ತಸ್ಯ ಇಂದ್ರಿಯ ದ್ವಾರಕತ್ವಂ ನಾಸ್ತಿ. ಯದ್ಯಪಿ ತಜ್ಜಾಗ್ರದವಸ್ಥಾಯಾಂ ಅನುಭೂಯತೆ ತಥಾಪಿ ತಸ್ಯ ಇಂದ್ರಿಯ ದ್ವಾರಕತ್ವಂ ನಾಸ್ತಿ ಇತಿ ಕೃತ್ವಾ ತಾದೃಶೇಷು ಜ್ಞಾನೇಷು ಜಾಗ್ರದವಸ್ಥಾಯಾಃ ಲಕ್ಷಣಸ್ಯ ಅವ್ಯಾಪ್ತಿಃ ಸ್ಯಾತ್. ಕಿಂತು ಯದಿ ಲಕ್ಷಣಂ ಏವಂ ಕ್ರಿಯತೆ ಇಂದ್ರಿಯವೃತ್ತಿ ಕಾಲೀನಾರ್ಥೋಪಲಂಭಃ ಜಾಗರಣಂ ತರ್ಹಿ ತತ್ರ ಅವ್ಯಾಪ್ತಿಃ ಪರಿಹೃತಾ ಭವತಿ. ಶುಕ್ತಿರಜತಾದಿಜ್ಞಾನಾನ ಅಪ್ರಾಮಾಣಿಕತ್ವಾತ್, ಶುಕ್ತಿರಜತಾದೀನಾಂ ಜ್ಞಾನಂ ಅಪ್ರಾಮಾಣಿಕಂ ಭವತಿ. ಅಪ್ರಾಮಾಣಿಕಂ ಇತ್ಯುಕ್ತೆ ಪ್ರಮಾಣಜನ್ಯಂ ನಾಸ್ತಿ ಇತ್ಯಭಿಪ್ರಾಯ. ಇಂದ್ರಿಯಾಣಿ ಪ್ರಮಾಣಾನಿ ಭವಂತಿ. ಶುಕ್ತಿರಜತಾದೀನಾಂ ಜ್ಞಾನಂ ಇಂದ್ರಿಯಜನ್ಯಂ ನ ಭವತಿ. ತರ್ಹಿ ತಜ್ಞಾನಂ ಕಥಂ ಭವತೀತಿ ಚೇತ್, ತಜ್ಞಾನಂ ಸಾಕ್ಷಿ ಪ್ರತ್ಯಕ್ಷಂ ಇತ್ಯುಚ್ಯತೆ. ಶುಕ್ತಿರಜತಂ ಸಾಕ್ಷಿಣ ಏವ ಭಾಷ್ಯತೆ. ತತ್ರ ಕಾಚಿತ್ ಪ್ರಕ್ರಿಯಾ ಅಪಿ ಅಸ್ಮಾಭಿರುಚ್ಯತೆ. ತತ್ರ ಶುಕ್ತೌ ಶುಕ್ತ್ಯವಚ್ಛಿನ್ನಂ ಯದ್ ಅಜ್ಞಾನಂ ವರ್ತತೆ ತತ್ ಅಜ್ಞಾನಂ ರಜತಾಕಾರೇಣ ಪರಿಣಮತೆ ಇತಿ. ಶುಕ್ತ್ಯವಚ್ಛಿನ್ನಂ ಯದ್ ಅಜ್ಞಾನಂ ವರ್ತತೆ ತತ್ ರಜತಾಕಾರೇಣ ಪರಿಣಮತೆ. ತತ್ ರಜತಂ ಸಾಕ್ಷಿಣ ಭಾಷ್ಯತೆ ಇತಿ ತತ್ರ ಪ್ರಕ್ರಿಯಾ ವರ್ತತೆ. ನಾಮ ತದ್ರಜತಂ ಸಾಕ್ಷಿಣ ಭಾಷ್ಯತೆ ಇತಿ ಕೃತ್ವಾ ತದ್ರಜತಂ ಸಾಕ್ಷಿ ಪ್ರತ್ಯಕ್ಷಂ ಭವತಿ ನತು ಇಂದ್ರಿಯ ಪ್ರತ್ಯಕ್ಷಂ. ಏವಂ ತರ್ಹಿ ತತ್ರ ಇಂದ್ರಿಯಸ್ಯ ಅಪೇಕ್ಷಾ ಕುತ್ರ ವರ್ತತೆ ಇತಿ ಕಶ್ಚನ ಪೃಚ್ಛೇತ್. ನಾಮ ಯದಿ ಅಸ್ಮಾಭಿಃ ಚಕ್ಷುರ್ ನಿಮೀಲ್ಯತೆ ತರ್ಹಿ ಶುಕ್ತಿರಜತಸ್ಯ ಪ್ರತ್ಯಕ್ಷಂ ನ ಭವಿತುಂ ಅರ್ಹತಿ. ಉದ್ಘಾಟಿತೆ ಏವ ಚಕ್ಷುಷಿ ಶುಕ್ತಿರಜತಸ್ಯ ಪ್ರತ್ಯಕ್ಷಂ ಅನುಭೂಯತೆ. ಏವಂ ಕೃತ್ವಾ ಅನ್ವಯಂ ವ್ಯತಿರೇಕಾಭ್ಯಾಂ ಅಸ್ಮಾಭಿರೇವಂ ನಿಶ್ಚೇತವ್ಯಂ ಭವತಿ, ಏವಂ ನಿಶ್ಚೇಯಂ ಭವತಿ ತತ್ರ ಇಂದ್ರಿಯ ಸಂಪ್ರಯೋಗಃ ಅಪೇಕ್ಷಿತಃ ಇತಿ. ಶುಕ್ತಿರಜತಸ್ಯ ಪ್ರತ್ಯಕ್ಷೆ ಇಂದ್ರಿಯ ಸಂಪ್ರಯೋಗಃ ಅಪೇಕ್ಷಿತಃ ಇತ್ಯೇತತ್ ಅನ್ವಯವ್ಯತಿರೇಕಾಭ್ಯಾಂ ನಿಶ್ಚೀಯತೆ. ತತ್ರ ಕಶ್ಚಿತ್ ಶಂಕಾ ಭವತಿ ಯದಿ ಶುಕ್ತಿರಜತಂ ಸಾಕ್ಷಿ ಪ್ರತ್ಯಕ್ಷಂ ಇತ್ಯುಚ್ಯತೆ ತರ್ಹಿ ತತ್ರ ಇಂದ್ರಿಯ ಸಂಪ್ರಯೋಗಸ್ಯ ಕಾ ಗತಿಃ. ಯತ್ ಅನ್ವಯವ್ಯತಿರೇಕಾಭ್ಯಾಂ ಇಂದ್ರಿಯ ಸಂಪ್ರಯೋಗಸ್ಯ ಅಪೇಕ್ಷಾ ನಿಶ್ಚಿತಾ ಭವತಿ ತಸ್ಯಾಃ ಕಾ ಗತಿಃ ಇತಿ ಕಶ್ಚನ ಪೃಚ್ಛೇತ್. ತದಾ ವಯಂ ಬ್ರೂಮಃ
तत्र इन्द्रियसंप्रयोगः शुक्तेः इदमंशज्ञाने अपेक्षितं वर्तते। तत्र शुक्तेः इदमंशः नाम अयम् इदं रजतम् इदं रजतम् इत्युच्यते खलु, तत्र इदमंशः शुक्तिगतो भवति। शुक्तेः इदमंशस्य साक्षात्कारे इन्द्रियः अपेक्षितो भवति, न तु रजतस्य प्रत्यक्षे। तत्र यद्रजतं भाति तत्तु साक्षिप्रत्यक्षम्, साक्षिणा भास्यते इति अस्माकं प्रक्रिया वर्तते। तदेवाश्रित्य इदमुच्यते शुक्तिरजतादिज्ञानानाम् अप्रामाणिकत्वात्, नाम इन्द्रियजन्यत्वं नास्ति इत्यभिप्रायः। तस्मात् तद्विषयस्य अव्यावहारिकत्वे अपि तद्विषयस्य शुक्तिरजतादीनां शुक्तिरजतज्ञानस्य यः विषयो वर्तते, शुक्तिरजतस्य यज्ज्ञानं तस्य विषयः रजतं, प्रातिभासिकं रजतं। तत् प्रातिभासिकं रजतं व्यावहारिकं न भवति, शुक्तिरजतं व्यावहारिकं न भवति अव्यावहारिकत्वे अपि। यद्यपि तत् व्यावहारिकं न भवति, व्यावहारिकं न भवति इत्युक्ते सोचित अर्थक्रियाकारित्व अक्षमं भवति इत्यभिप्रायः। अर्थक्रियाकारित्वक्षमं न भवति इत्यभिप्रायः, नाम यद्व्यावहारिकं वर्तते तत् अर्थक्रियाक्षमं भवति। यदि व्यावहारिकं किञ्चित् फलं वर्तते चेत् वयं भोक्तुं शक्नुमः, भोक्तुं शक्नुमः इत्युक्ते अर्थक्रियाकारित्वं वर्तते, किञ्चित् प्रयोजनं वर्तते। किन्तु प्रातिभासिकं चेत् अर्थक्रियाकारित्वं नास्ति। यदि प्रातिभासिकम् उदकम् अस्माभिर्दृश्यते चेत् तत् पातुं न शक्नुमः, यथा मरीच्युदकम्। मृगतृष्णिकायां यदुदकं दृश्यते तद्वयं पातुं न शक्नुमः, तस्मात् पिपासा निवृत्तिर्न जायते इत्युक्ते अर्थक्रियाकारित्वं तस्य नास्ति। एवमेव शुक्तिरजतादीनां व्यावहारिकत्वं नास्ति, अर्थक्रियाकारित्वं नास्ति। तथापि तेषां यज्ज्ञानं वर्तते तत् जागरिते अन्तर्भूतम् एव। जाग्रति जाग्रदवस्थायां यत् शुक्तिरजतादिकम् अनुभूयते तत् स्वप्नम् इति वक्तुं न शक्यते। यद्यपि तद् व्यावहारिकं न भवति तथापि तत् स्वप्नम् इति न वक्तुं शक्यते। तत् जाग्रदवस्थायाम् एव अन्तर्भूतम्। तस्मात् जागरितस्य यद् लक्षणं वर्तते तत् अस्मिन्नपि योजनीयं भवति। शुक्तिरजतादीनाम् अनुभवेपि जाग्रतः लक्षणं योजनीयं भवति इति कृत्वा जाग्रतः लक्षणे एवं परिष्कारः कृतो वर्तते। इन्द्रियवृत्तिकालीन अर्थोपलम्भः इति, इन्द्रियव्यापारकालीनत्वात् शुक्तिरजतादीनां यज्ज्ञानं भवति तत् इन्द्रियवृत्तिकालीनं भवति इति कृत्वा
जागरणतोपपत्तिहि नाम जागरणस्य लक्षणं तत्रापि युज्यते इत्यभिप्रायः। ज्ञानोत्पत्यादि प्रक्रिया च अधस्तादुक्तैव ज्ञानोत्पत्यादि प्रक्रिया जागृति ज्ञानं कथं उत्पद्यते तस्य काचित् प्रक्रिया अधस्तात् नाम पूर्वमेव विचारिता वर्तते उक्ता वर्तते पूर्वमेव अस्माभिर्दृष्टं कथं जागृति ज्ञानम् उत्पद्यते इत्यादिकं सर्वं तस्मात् तत् अत्र न विचार्यते इत्यभिप्रायः। एवं जाग्रद्भोगजनक कर्मक्षये स्वाप्नभोगजनक कर्मोदये च सति निद्राख्याया तामस्यावृत्या स्थूलदेहाभिमाने दूरीकृते सर्वेन्द्रियेषु देवतानुग्रहाभावात् निर्व्यापारतया लीनेषु विश्वोपि लीन इत्युच्यते। जाग्रदवस्थां विचार्य इदानीं स्वप्नावस्था विचार्यते। जाग्रद्भोगजनक कर्मक्षये अस्माकं यः जाग्रद्भोगो भवति सः कर्मनिमित्तको भवति। यावत्पर्यन्तं जाग्रद्भोगप्रदं कर्म भोगं जनयति तावत्पर्यन्तम् अस्माभिः जाग्रदवस्था अनुभूयते। पश्चात् यदा जाग्रद्भोगजनकं कर्म क्षीणं भवति कञ्चित् कालानन्तरं तत् क्षीणं भवति तदा जाग्रद्भोगः किञ्चित् कालं स्थगितं भवति। जाग्रद्भोगः स्थगितो भवति कञ्चित् कालं। जाग्रद्भोगजनककर्मक्षये तदा किं भवति स्वाप्नभोगजनककर्मणः उदयो भवति। स्वाप्नभोगजनकस्य कर्मणः उदयो भवति नाम कानिचन कर्माणि जाग्रद्भोगप्रदानि भवन्ति कानिचन अन्यादृशानि कर्माणि स्वप्नभोगप्रदानि भवन्ति इत्येतदवगन्तव्यम्। स्वप्नभोगप्रदं कर्म जाग्रद्भोगप्रदात् कर्मणः विलक्षणं भवति। कर्मसु न्यूनाधिकभावो वर्तते। यदि किञ्चित् कर्म प्रबलं भवति तर्हि जाग्रत्काले एव भोगं जनयेत्, किन्तु कर्म ईषद् दुर्बलं भवति चेत् स्वप्नावस्थायां भोगं जनयेत्। एवं वैलक्षण्यं वर्तते। जाग्रद्भोगजनककर्मक्षये स्वाप्नभोगजनककर्म उदये च सति तदा किं भवति निद्राख्यया तामस्यावृत्या तदा निद्राख्या काचित् तामसी वृत्तिः आविर्भवति।
निद्राख्या काचित् वृत्तिरस्ति इत्येतद् योगशास्त्रे प्रसिद्धं वर्तते। तत्र वृत्तिषु निद्रा इति काचित् वृत्तिरपि अभ्युपेता वर्तते योगशास्त्रे। अभाव प्रत्ययालम्बना वृत्तिर्निद्रा इति निद्रावृत्तेः लक्षणं पातञ्जले योगशास्त्रे अभिहितं वर्तते। निद्राख्यया तामस्यावृत्या, निद्राख्या काचित् तामसी वृत्तिः, तमोगुणात्मिका वृत्तिः, तया किं भवति इति चेत् स्थूलदेहाभिमाने दूरीकृते, अस्माकं स्थूलदेहे यः अभिमानो वर्तते सः दूरीकृतो भवति। नाम जीवः स्थूलदेहे अभिमानं विहाय स्वप्नं प्राप्नोति। सर्वेन्द्रियेषु देवतानुग्रहाभावात् तदा किं भवति? सर्वेन्द्रियेषु इन्द्रियाणि कदा कार्यं कुर्वन्ति इति चेत् यावत्पर्यन्तं देवताः इन्द्रियाणि अनुगृह्णन्ति तावत्पर्यन्तम् इन्द्रियाणां वृत्तिर्भवति। किन्तु यदा देवताः कञ्चित् कालं अनुग्रहं न कुर्वन्ति तदा इन्द्रियाणि लीनानि भवन्ति। इन्द्रियाणि स्वं स्वं व्यापारं त्यक्त्वा कारणे लीनानि भवन्ति। सर्वेन्द्रियेषु देवतानुग्रह अभावात् निर्व्यापारतया लीनेषु, इन्द्रियाणि निर्व्यापारतया स्वं स्वं व्यापारं विहाय लीनानि भवन्ति। तदा विश्वः अपि लीनः इत्युच्यते। विश्वः अपि लीनः इत्युच्यते। विश्वः कुत्र लीनः इति चेत् तैजसे लीनः इति वक्तुं शक्यते। विश्वः तैजसे लीनो भवति। नाम तदा अस्माकं नाम विश्व इति न भवति, प्रत्युत तैजस इत्यस्मादृशां जीवानां नामधेयं भवति। तदा च स्वप्नावस्था, तदा स्वप्नावस्था भवति। तत्र च अन्तःकरणगतवासनानिमित्तः इन्द्रियवृत्त्यभावकालीनः अर्थोपलम्भः स्वप्नः। तत्र नाम स्वप्नावस्थायाम् अन्तःकरणगत वासना निमित्तः अर्थोपलम्भः। स्वप्नावस्थायां यः अर्थोपलम्भो भवति, अर्थोपलम्भः इत्युक्ते विषयाणाम् अनुभवः, अर्थः इत्युक्ते विषयाः इत्यर्थः। विषयाणाम् उपलम्भः नाम अनुभवः। स्वप्ने विषयाणाम् अनुभवः कथं भवति इत्युक्ते अन्तःकरणगतवासनानिमित्तः जाग्रदवस्थायां ये अनुभवाः भवन्ति तेषाम् अनुभवानां वासनाः अस्माकम् अन्तःकरणे तिष्ठति।
ताः वासनाः स्वप्ने अर्थोपलम्भस्य निमित्ताः भवन्ति। नाम जाग्रदवस्थायां यद्दृष्टं यच्छुतं तज्जनिताया वासना वर्तते तस्याः एव तेभ्यः एव जाग्रदवस्थायां न स्वप्नावस्थायां विषयाः अनुभूयन्ते। नाम जाग्रदवस्थायां कश्चन मया दृष्टश्चेत् स्वप्नावस्थायां स एव मया दृश्यते प्रायः। अन्तःकरणगतवासनानिमित्तः इत्युक्ते वासनाः तत्र निमित्तकारणानि भवन्ति। स्वप्नदृश्यानां निमित्तकारणानि वासनाः भवन्ति। उपादानकारणं किं भवति इत्येतदग्रे दृश्यते। वासनाः उपादानकारणं न भवति भवन्ति निमित्तकारणानि भवन्ति। तदा इन्द्रियवृत्ति अभावकालीनः अर्थोपलम्भः स्वप्नः। तत्र इन्द्रियवृत्तिर्नास्ति, स्वप्नावस्थायाम् इन्द्रियवृत्तिः नास्ति इति कृत्वा इन्द्रियवृत्त्यभावकालीनः अर्थोपलम्भः इति स्वप्नस्य लक्षणम् एवं वक्तुं शक्यते। अन्तःकरणगतवासनानिमित्तः इन्द्रियवृत्त्यभावकालीनः अर्थोपलम्भः स्वप्नः इति स्वप्नस्य लक्षणम्। तत्र मन एव गजतुरगाद्यर्थाकारेण विवर्तते अविद्यावृत्त्या च ज्ञायते इति केचित्। अत्र स्वप्नावस्थायाः स्वप्नावस्थायां ये विषयाः दृश्यन्ते तेषां निमित्तकारणं वासनाः इत्येतदस्माभिर्दृष्टम्। इदानीं तस्य उपादानं किम्? स्वप्ने दृश्यमानानां विषयाणाम् उपादानकारणं किम् इत्यत्र पक्षद्वयं वर्तते। एकः पक्षः अन्तःकरणम् एव स्वप्नविषयाणाम् उपादानम् इति। नाम अन्तःकरणम् एव स्वप्नविषयाकारेण परिणमते एकः पक्षः। अपरः पक्षः अस्माकम् अविद्या एव विषयाकारेण परिणमते इति अपरः पक्षः। एवं पक्षद्वयम् इदानीमभिधीयते। तत्र इत्युक्ते स्वप्नावस्थायां मनः एव अन्तःकरणम् एव गजतुरगाद्यर्थाकारेण गजतुरगादि अर्थाकारेण विषयाकारेण विवर्तते परिणमते। एवं स्वप्नविषयाणामुत्पत्तिः एवं भवति। तर्हि तस्य ज्ञानं कथं भवति? अत्र एतदवधेयम्। एकः विषयः अस्ति, केवलेन विषयेन अनुभवः न भवति, विषयस्य ज्ञानम् अप्यपेक्षितम्। ज्ञानं नाम वृत्तिज्ञानम् अपेक्षितं भवति। तत्र विषयः अपेक्षितः, विषयाकारः विषयाकारा वृत्तिरप्यपेक्षिता भवति। तदा एव अस्माकम् अनुभवो भवति। तस्मात् अत्र विषयः कः इत्येतद् वक्तव्यम्। विषयस्य यज्ज्ञानं भवति वृत्त्यात्मकम्,
ಕಾರಣಕಂ ತತ್ ಕೀದೃಶಂ ಇತ್ಯಪಿ ವಕ್ತವ್ಯಂ ಭವತಿ. ತಸ್ಮಾದೇವ ಅಸ್ಮಿನ್ ಪಕ್ಷೇ ಏವಮುಚ್ಯತೆ ಮನಃ ವಿಷಯಾಕಾರೇಣ ವಿವರ್ತತೆ ಅವಿದ್ಯಾವೃತ್ಯಾ ಚ ಜ್ಞಾಯತೆ ಇತಿ. ತಸ್ಯ ವಿಷಯಸ್ಯ ಜ್ಞಾನಂ ಕಥಂ ಭವತಿ ಇತಿ ಚೇತ್ ಅವಿದ್ಯಾವೃತ್ಯಾ ಜ್ಞಾಯತೆ ಇತಿ. ನಾಮ ಅವಿದ್ಯಾ ಏವ ವೃತ್ಯಾಕಾರೇಣ ಪರಿಣಮತೆ. ಅವಿದ್ಯಾಯಾಂ ಕಾಚಿತ್ ವೃತ್ತಿರ್ಜಾಯತೆ ತಯಾ ವೃತ್ಯ ಸಹ ವಿಷಯಃ ಜ್ಞಾಯತೆ ಇತಿ. ಇತಿ ಕೇಚಿತ್ ನಾಮ ತತ್ರ ಸ್ವಪ್ನೆ ಅಂತಃಕರಣ ವೃತ್ತಿರ್ನ ಸ್ವೀಕ್ರಿಯತೆ ಜಾಗ್ರದವಸ್ಥಾಯಾಂ ಯತ್ ಅನುಭೂಯತೆ ಇಂದ್ರಿಯದ್ವಾರ ಯದ್ ಅನುಭೂಯತೆ ತತ್ರ ಅಸ್ಮಾಭಿಃ ಅಂತಃಕರಣ ವೃತ್ತಿ ಸ್ವೀಕ್ರಿಯತೆ. ಯದಿ ಮಯಾ ಘಟಃ ಪ್ರತ್ಯಕ್ಷೀಕ್ರಿಯತೆ ಚೇತ್ ಘಟಾಕಾರ ಕಾಚಿದ್ ಅಂತಃಕರಣ ವೃತ್ತಿ ಇತ್ಯಭಿಧೀಯತೆ. ಕಿಂತು ಏಷಾಂ ಮತೆ ಸ್ವಪ್ನೆ ವಿಷಯಾಕಾರ ಅಂತಃಕರಣ ವೃತ್ತಿ ಇತಿ ನೋಚ್ಯತೆ. ಕಿಂತು ವಿಷಯಾಕಾರ ಅವಿದ್ಯಾವೃತ್ತಿ ಇತಿ ಏತೇಷಾಂ ಮತ. ನಾಮ ತತ್ರ ವಿಷಯ ಅಂತಃಕರಣ ಪರಿಣಾಮ ರೂಪ, ವಿಷಯ ಅಂತಃಕರಣ ಪರಿಣಾಮ ರೂಪ. ಕಿಂತು ವಿಷಯಾಕಾರಾಯ ವೃತ್ತಿರ್ಭವತಿ ಸಾ ಅವಿದ್ಯಾ ಪರಿಣಾಮ ರೂಪ ಇತ್ಯೇತೇಷಾಂ ಮತ. ಇದಾನೀಂ ಅನ್ಯಾ ಅಪಿ ಅನ್ಯದ್ ಮತಂ ವರ್ತತೆ ಅಸ್ಮಿನ್ನೇವ ವಿಷಯೇ ಅನ್ಯಃ ಪಕ್ಷಃ ಅವಿದ್ಯಾ ಏವ ಶುಕ್ತಿರಜತಾದಿವತ್ ಸ್ವಪ್ನಾರ್ಥಾಕಾರೇಣ ಪರಿಣಮತೆ ಜ್ಞಾಯತೆ ಚ ಅವಿದ್ಯಾವೃತ್ಯಾ ಇತ್ಯನ್ಯೇ. ಅಸ್ಮಿನ್ ಪಕ್ಷೇ ಅವಿದ್ಯಾ ಏವ ವಿಷಯಾಕಾರೇಣ ಪರಿಣಮತೆ ತಸ್ಯ ಜ್ಞಾನಂ ಅಪಿ ಅವಿದ್ಯಾ ಏವ ಅವಿದ್ಯಾ ಏವ ಜ್ಞಾಯತೆ. ನಾಮ ಅವಿದ್ಯಾವೃತ್ಯಾ ಏವ ಜ್ಞಾಯತೆ ಅಪಿ ಇತಿ ಅನ್ಯೇಷಾಂ ಮತಂ. ಅವಿದ್ಯಾ ಏವ ಶುಕ್ತಿರಜತಾದಿವತ್ ಸ್ವಪ್ನಾರ್ಥಾಕಾರೇಣ ಪರಿಣಮತೆ. ನಾಮ ಅಸ್ಮಿನ್ ಪಕ್ಷೇ ಅಂತಃಕರಣಂ ಉಪಾದಾನಂ ನ ಭವತಿ. ಅಂತಃಕರಣಂ ಸ್ವಪ್ನ ವಿಷಯಾಣಾಂ ಉಪಾದಾನಂ ಇತಿ ಅಸ್ಮಿನ್ ಪಕ್ಷೇ ನಾಸ್ತಿ. ಅವಿದ್ಯಾ ಏವ ಸ್ವಪ್ನ ಪದಾರ್ಥಾನಾಂ ಉಪಾದಾನಂ ಭವತಿ. ಅಪಿ ಚ ಸ್ವಪ್ನೇ ಯಾಹ ವೃತ್ತಯಃ ಭವಂತಿ ತಾಹ ಅಪಿ ಅವಿದ್ಯಾವೃತ್ತಯಃ ಏವ ಅವಿದ್ಯಯಾ ಏವ ಜ್ಞಾಯತೆ. ಅವಿದ್ಯಾವೃತ್ಯಾ ಏವ ಜ್ಞಾಯತೆ ಚ ಅವಿದ್ಯಾವೃತ್ಯಾ. ನಾಮ ಅವಿದ್ಯಾವೃತ್ಯಾ ಏವ ಸ್ವಪ್ನ ವಿಷಯಾಣಾಂ ಜ್ಞಾನಂ ಅಪಿ ಭವತಿ ಇತಿ ಅನ್ಯೇ ಇತ್ಯನ್ಯೇಷಾಂ ಮತಂ. ಅತ್ರ ಪಕ್ಷದ್ವಯಂ ಉಪಸ್ಥಾಪ್ಯ ಕಶ್ಚನ ಪೃಚ್ಛತಿ ಕಃ ಪಕ್ಷಃ ಶ್ರೇಯಾನ್ ಇತಿ. ಆಚಾರ್ಯೈಃ ಪಕ್ಷದ್ವಯಂ ಉಪಸ್ಥಾಪಿತಂ ತದಾ ಕಶ್ಚನ ಪೃಚ್ಛತಿ ಕಃ ಪಕ್ಷಃ ಶ್ರೇಯಾನ್ ಇತಿ. ತತ್ರ ಸಿದ್ಧಾಂತಿ ಬ್ರೂತೆ ಆಚಾರ್ಯಃ ಬ್ರೂತೆ ಉತ್ತರಃ. ನಾಮ ಉತ್ತರಃ ಪಕ್ಷಃ ಶ್ರೇಯಾನಿತಿ. ಉತ್ತರಃ ಪಕ್ಷಃ ಇತ್ಯುಕ್ತೆ ಅವಿದ್ಯಾ ಏವ ವಿಷಯಾಕಾರೇಣ ಪರಿಣಮತೆ ಅವಿದ್ಯಾವೃತ್ಯಾ ಏವ ಜ್ಞಾಯತೆ ಇತ್ಯಯಂ ಪಕ್ಷಃ ಏವ ಆಚಾರ್ಯಾಣಾಂ ಸಮ್ಮತಃ ಇತಿ. ತತ್ರ ಹೇತುಃ ಅವಿದ್ಯಾಯಾ ಏವ ಸರ್ವತ್ರ ಅರ್ಥಾಧ್ಯಾಸ ಜ್ಞಾನಾಧ್ಯಾಸೋಪಾದಾನತ್ವೇನ ಕ್ಲುಪ್ತತ್ವಾತ್ ಇತಿ. ದ್ವಿತೀಯ ಪಕ್ಷ ಉತ್ತರ ಪಕ್ಷ ಏವ ಶ್ರೇಯಾನ್ ಇತಿ
इत्यत्र कः हेतुः इति चेत् अन्न अन्यत्र सर्वत्र यथा शुक्तिरजतादिषु शुक्तिरजतादिषु प्रदेशेषु प्रातिभासिकस्य रजतस्य उपादानम् अविद्या इत्येव स्वीकृता वर्तते। नाम सर्वस्यापि अध्यासस्य उपादानम् अविद्या इति अन्यत्र सर्वत्र स्वीकृतं वर्तते। तत्र अध्यासद्वयं भवति, एकः अर्थाध्यासः इति। अर्थाध्यासः इत्युक्ते अध्यस्यमानः विषयः, अध्यासे यः विषयः अस्ति सः अर्थाध्यासः इत्युच्यते। तत्र अध्यासशब्दस्य व्युत्पत्तिः कर्मव्युत्पत्तिर्भवति। अध्यस्यते इति अध्यासः इति कर्मव्युत्पत्तिः, अध्यस्यते इति अध्यासः। अर्थः च असौ अध्यासः अर्थाध्यासः। अध्यस्यते इति अध्यासः, अर्थः च असौ अध्यासः अर्थाध्यासः, कर्मधारयसमासः। अत्र अर्थः नाम विषयः, विषयः अपि अध्यासः इत्युच्यते कर्मव्युत्पत्त्या। अपरः ज्ञानाध्यासः इति। ज्ञानाध्यासः इत्यत्र अध्यासशब्दस्य व्युत्पत्तिरन्या वर्तते। तत्र अध्यसनम् अध्यासः इति भावव्युत्पत्तिः, अध्यसनम् अध्यासः इति भावव्युत्पत्तिः। ज्ञानम् एव अध्यासः ज्ञानाध्यासः, कर्मधारयः। अत्र ज्ञानम् एव अध्यासपदेन अभिधीयते। नाम अध्यस्यमानस्य विषयस्य ज्ञानात्मिकाया वृत्तिर्भवति, सा वृत्तिः ज्ञानाध्यासः इत्युच्यते। तत्र अन्यत्र सर्वत्रापि सिद्धान्ते अर्थाध्यासस्य ज्ञानाध्यासस्य उभयोश्च उपादानत्वेन अविद्या एव स्वीकृता वर्तते इति स्वप्नेपि तथा स्वीकारः युक्ततरः इति ग्रन्थकर्तॄणाम् अभिप्रायः। अविद्याया एव सर्वत्र सिद्धान्ते, सर्वत्र नाम शुक्तिरजतादिषु अर्थाध्यासज्ञानाध्यास उपादानत्वेन अर्थाध्यासस्य ज्ञानाध्यासस्य उभयोश्च उपादानत्वेन अविद्यायाः एव क्लृप्तत्वात् अविद्यायाः एव स्वीकृतत्वं वर्तते। तस्मात् अत्रापि स्वप्नेऽपि अविद्यायाः एव उभयोरप्युपादानत्वं युक्ततरम् इति। तस्मादेव उत्तरः पक्षः श्रेयान् इति आचार्याणाम् अभिप्रायः। एवं सति तत्र अन्या आशंका भवति, क्वचित् वेदान्तेषु अन्तःकरणस्य हेतुत्वम् उक्तं वर्तते, अन्तःकरणम् एव स्वप्नविषयाणां हेतुः इति,
कारणम् इति। स्वप्नविषयाणां कारणम् अन्तःकरणम् इति क्वचित् अभिहितं वर्तते वेदान्ते। तस्य कः अभिप्रायः इति कश्चन पृच्छेत्, तत्र समाधानमित्थं वर्तते, मनोगतवासनानिमित्तत्वेन च क्वचिन् मनः परिणामत्वव्यपदेशात्। क्वचित् वेदान्तेषु क्वचित् स्वप्नपदार्थानां मनः परिणामत्वम् उक्तं वर्तते। मनः एव स्वप्नपदार्थरूपेण दृश्यते इति क्वचित् उक्तं वर्तते। तस्य कः अभिप्रायः, तादृशानां वचनानां का गतिः इति चेत्, तस्य अभिप्रायः इत्थं वर्तते, मनोगतवासनानिमित्तत्वेन। तत्र यद्यपि उपादानम् इत्युक्तं वर्तते, किन्तु वस्तुतः उपादानत्वं न विवक्षितम्, किन्तु मनोगतवासनायाः तत्र निमित्तत्वम् एव अभिप्रेतम् इत्याशयः। मनोगतवासनानिमित्तत्वेन च क्वचित् मनः परिणामत्वव्यपदेशात्। यदि क्वचित् मनः एव विषयाकारे स्वप्ने विषयाकारेण परिणमते इति क्वचित् दृश्यते चेत्, तस्य अभिप्रायः अयम्, नाम वस्तुतः मनसः परिणामः इति न अभिप्रायः, किन्तु मनोगताया वासना वर्तते, सा वासना स्वप्नविषयाणां निमित्तं भवति इत्येव तस्य अभिप्रायः। उपादानं तु अविद्या एव। तत्र स्थापयामः। ओम् पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम् शान्तिः शान्तिः शान्तिः। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम्।